ॐ सदाशिवसमारम्भां शङ्कराचार्यमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। खानिलाग्न्यब्धरित्र्यन्तं स्रक्फणीवोद्गतं यतः ध्वान्तच्छिदे नमस्तस्मै हरये बुद्धिसाक्षिणे। अलब्ध्वातिशयं यस्मात् व्यावृत्तास्तमबाधयः गरीयसे नमस्तस्मा अविद्याग्रन्थिभेदिने। नैष्कर्म्यसिद्धेः प्रथमे अध्याये 37तमः श्लोकः। तत्र व्याख्यानम् एवं ज्ञानमेव कैवल्यसाधनं न कर्म इति उपपादितम् अर्थम् उपसंहरति। एतावता ग्रन्थसन्दर्भेण ज्ञानमेव कैवल्यसाधनं कर्म कैवल्यसाधनं न भवति इत्येतत् उपपादितम्। इदानीम् अयमर्थः उपसंह्रियते। तत्र सम्बन्धः स्वपक्षस्य मूले सम्बन्धः स्वपक्षस्य हेत्ववष्टम्भेन समर्थितत्वात् निराशङ्कम् उपसंह्रियते। सिद्धान्तिना स्वपक्षः हेत्ववष्टम्भेन समर्थितो वर्तते। तस्मात् स्वपक्षः अधुना निराशङ्को जातः। तत्र कापि आशङ्का न अवशिष्टा वर्तते। स्वपक्षः ज्ञानमेव कैवल्यसाधनम् इति यः पक्षः, अयं पक्षः साधीयान् वा न वा इत्यत्र काचिदाशङ्का नास्ति। कुतः इत्युक्ते तत्र हेतवः प्रदर्शिताः सन्ति। तस्मात् निराशङ्कम् उपसंह्रियते। मम पक्षः निराशङ्कः इति उपसंहारः क्रियते। श्लोकः तस्माद् दुःखोदधेर्हेतोः अज्ञानस्यापनुत्तये सम्यक् ज्ञानं सुपर्याप्तं क्रिया चेन्नोक्तहेतुतः। तस्मात् इत्युक्ते पूर्वम् उक्तैः हेतुभिः, पूर्वं ये हेतवः अभिहिताः सन्ति तेभ्यः हेतुभ्यः दुःखोदधेः हेतोः अज्ञानस्य अपनुत्तये। अज्ञानं दुःखोदधेः हेतुर्भवति। दुःखम् एव उदधिः, दुःखोदधिः, अथवा दुःखानाम् उदधिः दुःखोदधिः। अयं संसारः दुःखानाम् उदधिः भवति इत्युक्ते दुःखानां सागरो भवत्ययं संसारः। तस्य संसारस्य हेतुः अज्ञानं। तस्य अज्ञानस्य अपनुत्तये, तस्य अज्ञानस्य नाशाय
सम्यग्ज्ञानं सुपर्याप्तं भवति, सम्यग्ज्ञानं समर्थं भवति इति सिद्धान्तः। तदा पूर्वपक्षी पृच्छति क्रिया चेत् इति। क्रिया अपि अज्ञाननिवृत्तये समर्था भवति इति चेत् इति पूर्वपक्षी पृच्छति। तदा सिद्धान्ती ब्रूते न, क्रिया समर्था न भवति, अज्ञाननिवृत्तौ क्रिया समर्था न भवति। कुतः? उक्तहेतुतः। तस्य हेतवः प्रागेव उक्ताः भवन्ति। कर्माज्ञानसमुत्थत्वात् इत्यादिभिः वाक्यैः क्रिया अज्ञाननिवृत्तये नालम् इत्येतत् उपपादितं भवति। व्याख्यानम् उक्तहेतुतः इति अज्ञानसमुत्थत्वोत्पाद्य फलत्वादिहेतुभ्य इत्यर्थः। हेतवः पूर्वं श्लोकेषु प्रतिपादिताः सन्ति। ते एव हेतवः अत्र व्याख्यानकृद्भिरपि अत्र निर्दिश्यन्ते। अज्ञानसमुत्थत्वम् एकः हेतुः अज्ञानसमुत्थत्वात् इति। अपरः हेतुः उत्पाद्यफलत्वादिति। एवं हेतवः प्रदर्शिताः सन्ति। इदानीम् अग्रिमस्य श्लोकस्य सम्बन्धः ननु बलवदपि सम्यग्ज्ञानं सत् अप्रमाणोत्थेन असम्यग्ज्ञानेन बाध्यमानम् उपलभामहे यत उत्पन्नपरमार्थबोधस्यापि कर्तृत्वभोक्तृत्वरागद्वेषादि अनवबोधोत्थप्रत्यया आविर्भवन्ति। न हि अबाधिते सम्यग्ज्ञाने तद्विरुद्धानां प्रत्ययानां सम्भवोऽस्ति इति पूर्वपक्षः। तत्र व्याख्यानं पठामः। यदुक्तं बलवद्धिप्रमाणोत्थम् इति तत्र अनुभवविरोधम् आशङ्कते। व्याख्याने यत् पूर्वं सिद्धान्तिना अभिहितमासीत् प्रमाणोत्थं सम्यग्ज्ञानं बलवद्भवति इति। सम्यग्ज्ञानं बलवत्, तस्मात् तत् अज्ञानेन वा अज्ञानसंस्कारेण वा न बाध्यते इत्येतत् पूर्वं सिद्धान्तिना उक्तमासीत्। तत्र पूर्वपक्षी अनुभवविरोधम् आशङ्कते। यद्भवता उच्यते सम्यग्ज्ञानम् अज्ञानेन न बाध्यते इति, तत्र अनुभवविरोधो वर्तते। कुतः इत्युक्ते अस्माभिः एवम् अनुभूयते ये ज्ञानिनः सन्ति तेषामपि अज्ञानम् अनुवर्तते इति। न केवलम् अज्ञानम् अनुवर्तते, अज्ञानकार्यभूतः संसारः अपि तेषामप्यनुवर्तते। ज्ञानिनः अपि संसारिणः एव दृष्टाः इति पूर्वपक्षी ब्रूते। पठ्यतां तत्र मूले ननु बलवदपि सम्यग्ज्ञानं सत् अप्रमाणोत्थेन असम्यग्ज्ञानेन। असम्यग्ज्ञानं यत् प्रमाणोत्थं न भवति, अप्रमाणोत्थेन असम्यग्ज्ञानेन बाध्यमानम् उपलभामहे। असम्यग्ज्ञानेन सम्यग्ज्ञानं बाध्यमानम् अस्माभिरनुभूयते। कथं? यतः उत्पन्नपरमार्थबोधस्यापि
कर्तृत्व भोक्तृत्व रागद्वेषादि अनवबोधोत्थ प्रत्यया आविर्भवन्ति ये उत्पन्न परमार्थ बोधाः सन्ति इत्युक्ते ज्ञानिनः उत्पन्नः परमार्थ बोधः यस्य सः उत्पन्न परमार्थ बोधः इति बहुव्रीहि समासः उत्पन्नः परमार्थ बोधः यस्य सः उत्पन्न परमार्थ बोधः तादृशस्यापि पुरुषस्य कर्तृत्व भोक्तृत्व रागद्वेषादि अनवबोधोत्थ प्रत्यया आविर्भवन्ति तादृशस्यापि ज्ञानिनः अनवबोधोत्थ प्रत्ययाः इत्युक्ते अज्ञानोत्थाः अज्ञानजनिताः प्रत्ययाः वृत्तयः तादृशस्यापि आविर्भवन्ति अज्ञानजनिताः प्रत्ययाः कीदृशाः इत्युक्ते कर्तृत्व भोक्तृत्व रागद्वेषादि कर्तृत्वादयः अहं कर्ता इत्ययं प्रत्ययः अज्ञानसमुत्थो भवति अहं भोक्ता इति प्रत्ययः अज्ञानसमुत्थो भवति रागः द्वेषः एतत् सर्वमपि अज्ञानसमुत्थो भवति अज्ञानसमुत्थं भवति तादृशाः प्रत्ययाः उत्पन्नसम्यग्ज्ञानस्यापि दृष्टाः ज्ञानी अपि आत्मानं कर्तारं मन्यमानः दृश्यते ज्ञानी अपि कदाचित् रागद्वेषवान् दृश्यते इति पूर्वपक्षी ब्रूते तस्मात् पूर्वपक्षिणा एवम् अवगम्यते सम्यग्ज्ञानम् अपि अज्ञानेन बाध्यते इति व्याख्यानं तावता कथं बाधः अवगम्यते इति अत आह कश्चन पृच्छति एकदेशी पृच्छति अस्तु नाम उत्पन्नसम्यग्ज्ञानस्यापि कर्तृत्वादयः एतावता कथं बाधः अवगम्यते यद्यपि ज्ञानिनः कर्तृत्वादयः सन्ति तथापि तस्य सम्यग्ज्ञानम् अज्ञानेन बाध्यते अथवा अज्ञानोत्थेन असम्यग्ज्ञानेन बाध्यते इत्येतत् कथं वक्तुं शक्यते इत्ययं प्रश्नः अत आह तस्य उत्तरत्वेन पूर्वपक्षी ब्रूते न हि अबाधिते सम्यग्ज्ञाने तद्विरुद्धानां प्रत्ययानां संभवोऽस्ति अबाधिते सम्यग्ज्ञाने यदि सम्यग्ज्ञानं न बाधितं भवति तर्हि तद्विरुद्धानां प्रत्ययानां संभवः नास्ति सम्यग्ज्ञानवति पुरुषे तद्विरुद्धानां प्रत्ययानाम् अनुभवः भवति तद्विरुद्धाः प्रत्ययाः अनुभूयन्ते तादृशाः प्रत्ययाः अबाधिते सम्यग्ज्ञाने न भवितुमर्हन्ति इति अर्थापत्तिः अर्थापत्ति प्रमाणेन एवमुच्यते उत्पन्न सम्यग्ज्ञाने अपि कर्तृत्वादयः प्रत्ययाः दृश्यन्ते एते प्रत्ययाः सम्यग्ज्ञाने अबाधिते न भवितुमर्हन्ति तस्मात् सम्यग्ज्ञानं बाधितं भवति इत्येतदवगन्तुं शक्यते इति
एवं पूर्वपक्षः तस्य उत्तरत्वेन अग्रिमः श्लोकः उपस्थाप्यते। तत्र व्याख्यानम् अस्तु तर्हि बाधकात् तस्मात् पूर्वं बाधितस्य बाधकत्वानुपपत्तेः मैवम् इति परिहरति। सिद्धान्ती इमाम् आशंकां परिहरति। बाधितस्य बाधकानुपपत्तेः यत् असम्यज्ञानम् अज्ञानं पूर्वं बाधितं वर्तते, बाधितम् असम्यज्ञानं बाधकं न भवितुमर्हति। यत् पूर्वमेव बाधितं तद् बाधकं भवितुं नार्हति। तस्मात् मैवम् एवं मा शङ्कीः इति परिहरति इति सिद्धान्ती चोद्यं परिहरति। नैतदेवम् इति नैतदेवं सम्बन्धे एवं एतत् एवं न कुतः एवं वक्तुं शक्यते। सम्यग्ज्ञानं न बाध्यते इत्येतत् कुतः वक्तुं शक्यते। तत्र हेतुः श्लोके प्रदर्श्यते। बाधितत्वादविद्यायाः विद्यां सा नैव बाधते तद्वासनानिमित्तत्वं यान्ति विद्यास्मतेर्ध्रुवम्। अविद्या विद्यां न बाधते इत्यत्र को हेतुः? सः हेतुः श्लोकस्य पूर्वार्धे उच्यते। अविद्यायाः बाधितत्वात् यदा विद्या उदेति तदा सा अविद्यां बाधते। तस्मात् उदितायां विद्यायाम् अविद्यायाः बाधितत्वात् सा विद्यां नैव बाधते। सा इत्युक्ते अविद्या विद्यां न बाधते। या पूर्वं बाधिता भवति सा न बाधते। सा बाधितुं समर्था न भवति। यथा युद्धे पूर्वमेव हतः कश्चन योद्धा अन्यान् हन्तुं न समर्थो भवति। यः पूर्वमेव हतः सः अन्यान् हन्तुं न समर्थो भवति। तथैव उदितायामेव विद्यायां बाधितम् अज्ञानं विद्यां बाधितुं न समर्थं भवति। तस्मात् बाधितत्वादविद्यायाः सा विद्यां नैव बाधते। व्याख्यानम् अस्तु तर्हि बाधकात् उत्तरकालम् उत्पन्न द्वैतप्रत्ययैः विद्यायाः बाधः इत्याशङ्क्य। तस्मिन्नपि काले बाधकविद्या संस्कारजनितप्रत्ययानां बलवत्वात् तेषाम् एव एतत्प्रत्ययबाधकत्वोपपत्तेः मैवम् इति परिहरति। अस्तु तर्हि पूर्वपक्षी पृच्छति तर्हि बाधकात् पूर्वपक्षिणा एतदङ्गीक्रियते।
यदा विद्या उदेति सा अविद्यां बाधते, तस्मात् सा बाधिता अविद्या विद्यां न बाधते इत्येतत् पूर्वपक्षिणा अङ्गीक्रियते। तथापि बाधकात् उत्तरकालम् उत्पन्नद्वैतप्रत्ययैः विद्यायाः बाधः। बाधकात् उत्तरकालम्, आदौ विद्या उदिता अस्ति, यदा विद्या उदेति तदा सा अविद्यां बाधते, ततः परं सा विद्या अपि गच्छति खलु, विद्या अपि नश्यति, विद्या अपि वृत्तिरूपा एव, सा वृत्तिः सर्वदा न तिष्ठति, सा विद्यारूपा वृत्तिरपि नश्यति। यदा सा विद्या नष्टा भवति तदा इत्युक्ते बाधकात् उत्तरकालम् उत्पन्नद्वैतप्रत्ययैः, विद्यायाः उत्तरकाले द्वैतप्रत्ययः उदेति। पूर्वसंस्कारवशात् वासनावशात् ज्ञानिनामपि द्वैतसंस्कारः उदेति, न द्वैतप्रत्ययः उदेति। द्वैतसंस्कारवशात् द्वैतप्रत्ययः उदेति। तैः प्रत्ययैः विद्यायाः बाधः इति आशङ्क्य। विद्यायाः उत्तरकाले ये द्वैतप्रत्ययाः उत्पद्यन्ते, तैः द्वैतप्रत्ययैः विद्यायाः बाधः स्यात् इति आशङ्क्य। एवं पूर्वपक्षिणा आशङ्क्यते। तदा सिद्धान्ती ब्रूते तस्मिन्नपि काले बाधकविद्या संस्कारजनितप्रत्ययानां बलवत्वात्, तस्मिन्नपि काले इत्युक्ते विद्यायाः उत्तरे काले, यद्यपि द्वैतवासनाजन्याः प्रत्ययाः उत्पद्यन्ते, तथापि बाधकविद्या संस्कारजनिताः प्रत्ययाः अपि तत्रापि उत्पद्यन्ते। विद्यायाः उत्तरे काले किं किं वर्तते इत्युक्ते अविद्यावासना तु अस्ति, द्वैतवासना तु अस्ति। तया वासनया द्वैतप्रत्ययाः उत्पद्यन्ते, तथापि तस्मिन्नेव काले विद्याजनितसंस्कारः यः वर्तते इत्युक्ते विद्यासंस्कारः, यदा विद्या उदेति तदा तस्याः अपि संस्कारः भवति खलु मनसि। विद्यासंस्कारः अपि कञ्चित् प्रत्ययं जनयति इत्युक्ते विद्याप्रत्ययः। विद्यासंस्कारजनितः कश्चन प्रत्ययः अपि तदा उदेति। तस्मात् तैः प्रत्ययैः, विद्याप्रत्ययैः इत्युक्ते विद्यासंस्कारजनितैः प्रत्ययैः अविद्यासंस्कारजनिताः प्रत्ययाः अभिभूयन्ते, बाध्यन्ते। तस्मात् तदा अपि द्वैतसंस्कारजनितैः प्रत्ययैः विद्यायाः बाधः न भवति इत्यभिप्रायः। इत्युक्ते यदा विद्या उदेति तस्मिन् काले तत् अविद्यां बाधते, ततः परं
विद्यासंस्कारः तिष्ठति। सः विद्यासंस्कारः भूयोऽपि विद्याप्रत्ययं जनयति। तस्मात् तत् उत्तरकाले उत्पन्नानाम् उत्तरकाले ये द्वैतप्रत्ययाः उत्पद्यन्ते तान् बाधितुं समर्थो भवति सः विद्याप्रत्ययः। एवं सति उत्पन्नविद्यस्य विद्यायाः कदाचिदपि अविद्याप्रत्ययैः बाधो न भवति इत्यभिप्रायः। यदि कस्यचित् बाधो भवति तर्हि सः उत्पन्नविद्यो न भवति इत्यभिप्रायः। अज्ञानिनः एव कदाचित् अज्ञानी एव आत्मानं विद्वांसं मन्यते, तादृशस्य एव अविद्याप्रत्ययैः बाधो भवति। तादृशस्य विद्याप्रत्ययः विद्याप्रायस्य प्रत्ययस्य इत्युक्ते वस्तुतः तस्य विद्याप्रत्ययो नास्ति, किन्तु परोक्षज्ञानं किञ्चित् स्यात्, तस्य एव अविद्याप्रत्ययैः बाधो भवति। यः ज्ञानी वर्तते तस्य विद्याप्रत्ययस्य अविद्याप्रत्ययैः बाधो न भवति इत्यभिप्रायः। बाधकविद्यासंस्कारजनितप्रत्ययानां बलवत्वात् ज्ञानिनः विद्यासंस्कारजनितप्रत्ययाः बलवन्तो भवन्ति। तस्मात् तेषाम् एव एतत्प्रत्ययबाधकत्वोपपत्तेः। तेषामेव इत्युक्ते विद्याप्रत्ययाः एव अविद्याप्रत्ययं बाधन्ते, न तु तद्विपरीतम् इत्येतत् श्लोकस्य द्वितीयार्धेन उच्यते। तद्वासनानिमित्तत्वं यान्ति विद्यास्मृतेर्ध्रुवम्। तद्वासनाः इत्युक्ते विद्यावासनाः, विद्यासंस्काराः विद्यास्मृतेः निमित्तत्वं ध्रुवं यान्ति। ध्रुवम् इत्युक्ते निश्चयेन विद्यास्मृतेः निमित्तत्वं यान्ति इत्युक्ते विद्यावासनाः विद्यास्मृतिं जनयन्ति। तदा ताः विद्यास्मृतयः अविद्याप्रत्ययान् बाधन्त्यस्तिष्ठन्ति। अग्रिमस्य श्लोकस्य सम्बन्धः कर्माज्ञानसमुत्थत्वात् इत्युक्तो हेतुः तस्य च समर्थनं पूर्वमेवाभिहितं हितं सम्प्रेप्सताम् इत्यादिना तदभ्युच्चयार्थम् अविद्यान्वयेन च संसारान्वयं प्रदर्शयिष्यामि इत्यत आह। व्याख्यानं पठ्यते। वृत्तसंकीर्तनपूर्वकं वर्तिष्यमाणस्य ग्रन्थस्य तात्पर्यमाह। यत्पूर्वम् उक्तं
पूर्वं वृत्तं तत् आदौ उच्यते, तत् आदौ संकीर्त्यते, तत्पूर्वकं वर्तिष्यमाणस्य ग्रन्थस्य अग्रिमस्य ग्रन्थभागस्य तात्पर्यम् आह। तथेति तथेति इत्यस्ति, किन्तु अत्र कर्मज्ञानेति पाठः साधीयानिति भाति। तत्र मूले कर्माज्ञानेति पंक्तिर्वर्तते, तस्मादत्रापि कर्माज्ञानेति इति प्रतीकग्रहणं साधीयः इति भावयामि। मूले कर्माज्ञानसमुत्थत्वात् इत्युक्तो हेतुः। कर्म अज्ञानं न नाशयति इत्यत्र कश्चन हेतुरभिहितः कर्माज्ञानसमुत्थत्वादिति। तस्य च समर्थनं पूर्वमेव अभिहितम्। तस्य हेतोः समर्थनं पूर्वम् अभिहितमासीत्। इत्युक्ते कर्म अज्ञानसमुत्थम् इत्येतत् कथं वक्तुं शक्यते इत्येतत् पूर्वमुक्तमासीत्। हितं सम्प्रेप्सताम् इत्यादिभिः, हितं सम्प्रेप्सताम् इत्यादिना श्लोकेन तस्य हेतोः समर्थनमुक्तमासीत्। इदानीं तदभ्युच्चयार्थम् इत्युक्ते हेत्वन्तरप्रदर्शनार्थम् इत्यर्थः। अभ्युच्चयः इत्युक्ते अत्र हेत्वन्तरप्रदर्शनम्। हेत्वन्तरम् इत्युक्ते कर्म अज्ञानं कुतो न नाशयति, कर्म अज्ञानं न नाशयति इत्यत्र अन्यः हेतुरुच्यते। सः हेतुः कः इत्युक्ते कर्मणः संसारान्वयित्वम्। कर्म संसारान्वयी भवति इत्युक्ते यदा संसारः वर्तते तदा कर्म तिष्ठति। यावत् संसारभावी भवति कर्म, यत् संसारकाले तिष्ठति तत् अज्ञानं न नाशयति इत्येतत् निश्चेतुं शक्यते। यदि कर्म संसारनाशकं स्यात् तर्हि संसारकालेन तिष्ठेत् कर्म। कृते कर्मणि संसारः नश्येत् खलु। कर्मणि कृते सति अज्ञानं नश्येत्, अज्ञानं नश्यति चेत् संसारोऽपि नश्येत्। तस्मात् यस्मात् संसारकाले कर्म स्वात्मानं लभते तस्मात् कर्म संसारहेतुभूताज्ञाननाशकं न भवति इत्येतत् निश्चीयते। वस्तुतः अन्वयव्यतिरेकाभ्याम् एतद् निश्चीयते। व्याख्यानं चकारः संसारस्य तदभ्युच्चयार्थं मूले तदभ्युच्चयार्थम्
अविद्यान्वयेन च संसारान्वयं प्रदर्शयिष्यामि. अविद्यान्वयेन संसारान्वयं. यावदविद्या वर्तते तावत् संसारः, यावत् संसारो वर्तते तावत् कर्म इत्येतत् अन्वयेन प्रदर्श्यते. प्रदर्शयिष्यामि इत्यत आह. अन्वयं प्रदर्शयिष्यामि इति मत्वा ग्रन्थकृत् इमं श्लोकम् आह. अत्र व्याख्यानं चकारः अविद्यान्वयेन च इत्यत्र चकारः. चकारेण किं द्योत्यते इत्युक्ते संसारस्य अविद्यान्वयवत् तद्व्यतिरेके व्यतिरेकस्यापि समुच्चयार्थः. अस्मिन् श्लोके अन्वयः उच्यते, अग्रिमे श्लोके व्यतिरेकोऽप्युच्यते. इत्युक्ते अविद्यायां सत्यां संसारः तिष्ठति इति अन्वयः. असत्याम् अविद्यायां संसारो नास्ति इति व्यतिरेकः. संसारे अविद्यायाम् असत्यां संसारः न अस्ति इति व्यतिरेकः. एतद्द्वयम् अपि प्रदर्श्यते. तस्मात् च इत्यनेन व्यतिरेकोऽप्यवगन्तव्यः. श्लोकः ब्राह्मण्याद्यात्मके देहे लात्वानात्मेति भावनां श्रुतेः किंकरतामेति वाङ्मनः कायकर्मसु. ब्राह्मण्याद्यात्मके देहे अयं देहः ब्राह्मण्यादिगुणवान् भवति. ब्राह्मण्यम् इत्युक्ते ब्राह्मणत्वं. ब्राह्मणत्वं नाम कस्य धर्मः? आत्मनो वा देहस्य वा इत्युक्ते ब्राह्मणत्वं देहस्य धर्मो भवति. शरीरं ब्राह्मणो वा क्षत्रियो वा भवति. तस्मात् ब्राह्मण्याद्यात्मके देहे, ब्राह्मणत्वादिमति देहे. ब्राह्मणत्वं नाम वर्णः. अनेन वर्णाः, आश्रमाः, वयः, अवस्था एतत् सर्वं ग्राह्यं भवति. अहं ब्राह्मणः, अहं गृहस्थः इति आश्रमाभिमानो वर्तते. अहं युवा, अहम् अष्टवर्षीयः, अहं युवा, अहं वृद्धः एवं अभिमानाः भवन्ति. तदेवात्राभिधीयते ब्राह्मण्याद्यात्मके देहे आत्मा इति भावनां लात्वा. आत्मा इति भावनां लात्वा. लात्वा इत्युक्ते भावनां कृत्वा इत्यभिप्रायः. अभिमानं कृत्वा. ना इत्युक्ते नरः इत्यर्थः. नृ शब्दः. ना नरौ नरः. नृशब्दस्य प्रथमैकवचनान्तं रूपं ना इति. अत्र ना
न आत्मा इति छेदो न कार्यः, न आत्मा इति छेदो न कार्यः, न आत्मा इति छेदः। न इत्युक्ते मनुष्यः, न इति आदौ योज्यं, न इति पदम् आदौ योज्यं। न ब्राह्मण्याद्यात्मके देहे आत्मा इति भावनां लात्वा वाङ्मनः कायकर्मसु श्रुतेः किंकरताम् एति इत्यन्वयः। न इत्युक्ते कश्चन मनुष्यः ब्राह्मण्याद्यात्मके देहे इत्युक्ते ब्राह्मणत्वादि धर्मवति देहे आत्मा इति भावनां लात्वा इत्युक्ते अहम् इति अभिमानं कृत्वा श्रुतेः किंकरताम् एति वाङ्मनः कायकर्मसु त्रिविधं कर्म भवति, वाचिकं कर्म, कायिकं कर्म, मानसं कर्म इति। तेषु त्रिषु कर्मसु श्रुतेः किंकरतामेति, श्रुतेः वेदस्य किंकरतां दास्यं प्राप्नोति इत्युक्ते यः वर्णाद्यभिमानवान् भवति सः एव श्रुत्युक्तान् विधिनिषेधान् अनुतिष्ठति। अहं ब्राह्मणः, अहं श्रुत्या अस्मिन् कर्मणि चोदितः अस्मि, अहं श्रुत्या अस्मिन् कर्मणि नियुक्तः अस्मि, तस्मात् मया इदं कार्यम् इति सः चिन्तयति। यः अभिमानवान् वर्तते सः एवं चिन्तयेत्। यस्य अभिमानं नास्ति, यस्य अभिमानो नास्ति, शरीरेषु शरीरादिषु यस्य अभिमानो नास्ति सः एवं न चिन्तयति। अहं कर्ता, अहं श्रुत्या एवं चोदितोऽस्मि, मया इदं कार्यं, मया इदं न कार्यं, मया अस्य फलं भोक्तव्यं, मया अस्य फलं न भोक्तव्यम् इत्येतत् सः न चिन्तयति। एतादृशी चिन्ता अभिमानवतः एव भवति, न तु अभिमानरहितस्य ज्ञानिनः। व्याख्यानम्। वर्णाश्रमवयोवस्थाविशेषवति देहे, ब्राह्मण्याद्यात्मके देहे इत्युक्ते वर्णाश्रमवयोवस्थाविशेषवति देहे। अस्मिन् देहे एते विशेषाः भवन्ति, एते धर्माः भवन्ति। वर्णः, आश्रमः, ब्राह्मणाद्याः वर्णाः, ब्रह्मचार्यादयः आश्रमाः, वयः, वयः इत्युक्ते अष्टवर्षीयत्वम् इत्यादिकम्। अपि च अवस्था, जातपुत्रः, कृष्णकेशः इति अवस्था भवति। वस्तुतः कर्मकाण्डगतानि, कर्मकाण्डगताः विधयः वर्णादीन् उद्दिश्य एव कर्माणि चोदयन्ति। यथा ब्राह्मणेन इदं कुर्यात्, ब्राह्मणः इदं कुर्यात्, बृहस्पतिसवः इति कश्चन यागो वर्तते, बृहस्पतिसवः इति। ब्राह्मणः इमं यागं कुर्यात् इति ब्रूते।
अपि च क्षत्रियेण इदं कार्यं, राजन्येन इदं कार्यं, राज्ञा इदं कार्यं, वैश्येन इदं कार्यम्, एवं वर्णान् उद्दिश्य कानिचन कर्माणि विधीयन्ते। अपि च कदाचित् आश्रमम् उद्दिश्यापि कर्माणि विधीयन्ते। ब्रह्मचारिणा इदं कार्यं, गृहस्थेन इदं कार्यम् इति। अपि च कदाचित् वयः उद्दिश्य किञ्चित् विधीयते, यथा 8 वर्षं ब्राह्मणमुपनयीत इति। यः ब्राह्मणः 8 वर्षो भवति सः उपनेतव्यः। तस्य उपनयनं कार्यम् इति वयः आश्रित्य विधिर्वर्तते। अपि च अवस्था, जातपुत्रः कृष्णकेशः अग्निनादधीत इति अवस्थाम् उद्दिश्य किञ्चित् कर्म विधीयते। एवं वर्णाश्रमवयोवस्था विशेषवति देहे न इत्युक्ते पुरुषः आत्मेति भावनां लात्वा इत्युक्ते समुपादाय कृत्वा इत्यर्थः। आत्मा इति भावनां कृत्वा इत्युक्ते अहम् इति अभिमानं कृत्वा इति अविद्यान्वयो दर्शितः। एवं अविद्यान्वयः दर्शितो भवति। यस्य अभिमानो वर्तते सः अविद्यावान्, अविद्यया एव ईदृशः अभिमानो भवति। इदानीं तदधीनं कर्तृत्वभोक्तृत्वादि संसारान्वयं दर्शयति। इदानीं तदधीनम् इत्युक्ते अविद्याधीनं कर्तृत्वभोक्तृत्वादि संसारान्वयं दर्शयति। इत्युक्ते तस्य कर्तृत्वादि संसारो भवति इत्येतत् प्रदर्श्यते। श्रुतेरिति, श्रुतेः किंकरतामेति। यः एवम् अभिमानवान् भवति सः श्रुतेः दासत्वम् एति, श्रुतेः सेवकताम् एति, प्राप्नोति। एति इत्युक्ते प्राप्नोति। व्याख्यानं किंकरताम् तन्नियोगात् तदुक्तकारिताम्। किंकरता इत्युक्ते तन्नियोगात् इत्युक्ते श्रुतौ ये नियोगाः सन्ति, ये विधयः सन्ति, तेभ्यः विधिभ्यः तदुक्तकारिता श्रुत्या यदुच्यते तदनेन क्रियते। यथोक्तकारिता, किंकरता इत्युक्ते यथोक्तकारिता इत्यर्थः। यत् श्रुत्या उच्यते तत् अयं करोति, यत् श्रुत्या प्रतिषिध्यते तदयं न करोति। एतत् अज्ञाने सत्येव भवति। अग्रिमस्य श्लोकस्य सम्बन्धः यस्मात् कर्माज्ञानसमुत्थम् एव तस्मात् तद्व्यावृत्तौ निवर्तते इत्युच्यते। यस्मात् कर्म अज्ञानसमुत्थं भवति तस्मात् तद्व्यावृत्तौ इत्युक्ते अज्ञानव्यावृत्तौ, अज्ञाने अपगते सति कर्म निवर्तते, कर्म अपि निवर्तते। अज्ञाने अपगते सति संसारो निवर्तते,
संसारे निवृत्ते सति कर्मापि निवर्तते इत्यभिप्रायः। अत्र व्यतिरेकः प्रदर्श्यते। पूर्वस्मिन् श्लोके अन्वयः प्रदर्शितो भवति, अस्मिन् श्लोके व्यतिरेकः। असत्याम् अविद्यायां संसाराभावः, असति संसारे कर्माभावः इति श्लोकः। दग्धाखिलाधिकारश्चेत् ब्रह्मज्ञानाग्निना मुनिः वर्तमानश्रुतेर्मूर्ध्नि नैव स्याद्वेद किङ्करः। मुनिः इत्युक्ते ज्ञानी, मननशीलः मुनिः। ब्रह्मज्ञानाग्निना दग्धाखिलाधिकारः चेत् सः ब्रह्मज्ञानाग्निना दग्धाखिलाधिकारो भवति। अत्र अधिकारः इत्युक्ते व्याख्याने अधिक्रियते कर्मणि अनेन इति अधिकारः। अनेन कर्मणि अधिक्रियते इति अधिकारः इत्युक्ते ब्राह्मण्याद्यभिमानः। ब्राह्मण्याद्यभिमानः एव अत्र अधिकारपदेन उच्यते। अस्य ज्ञानिनः सर्वे अधिकाराः दग्धा भवन्ति, भर्जिता भवन्ति, नष्टा भवन्ति। केन नष्टा इत्युक्ते ब्रह्मज्ञानाग्निना। ब्रह्मज्ञानम् एव अग्निः, अग्निसदृशं भवति ब्रह्मज्ञानम्। तेन ब्रह्मज्ञानेन अस्य सर्वे अभिमानाः दग्धा भवन्ति। तस्मात् तस्य अहं श्रुत्या चोदितो भवामि इति प्रत्ययः तस्य नोदेति। श्रुत्या अहम् अस्मिन् कार्ये नियुज्ये इति एतादृशी चिन्ता तस्य न भवति। तस्मात् सः वेदकिङ्करो न भवति, किन्तु सः श्रुतेः मूर्ध्नि वर्तमानो भवति। श्रुतेः मूर्धा इत्युक्ते वेदान्तः, वेदशिरः इत्युच्यते। श्रुतेः मूर्ध्नि वर्तमानः इत्युक्ते वेदान्ते वर्तमानः। अत्र वस्तुतः श्रुतेर्मूर्ध्नि इत्यनेन वेदान्ते यत् प्रतिपाद्यते ब्रह्म तद्विवक्षितं भवति। श्रुतेर्मूर्ध्नि वर्तमानः इत्युक्ते अहं ब्रह्मास्मि इति वर्तमानः। अहं ब्रह्मास्मि इति ब्रह्मभावेन वर्तमानः, ब्रह्मरूपेण वर्तमानः ज्ञानी। तादृशः वेदकिङ्करो न भवति, वेदकिङ्करः न स्यात्। इत्युक्ते सः मया एवं कार्यं श्रुत्या
अहं नियुक्तो भवामि, अस्मिन् कार्ये नियुक्तो भवामि इति न चिन्तयति। तस्य कर्तृत्वाद्यभिमानो नास्ति। तस्मात् श्रुतिः तं चोदयितुं समर्था न भवति। इत्युक्ते तस्य संसारोऽपि नास्ति, कर्मापि नास्ति। इदानीं एवम् अन्वयव्यतिरेकाभ्याम् एवं समर्थितं भवति, एतत् समर्थितं भवति। किम्? अविद्यायां सत्यां संसारः, संसारे सत्येव कर्म, अविद्यायाम् असत्यां संसाराभावः, संसाराभावे च कर्माभावः। तस्मात् संसारदशायामेव वर्तमानं कर्म संसारहेतुभूतम् अज्ञानं न नाशयति इति। यत् संसारदशायां दृश्यते तत् संसारनाशकत्वेन न वक्तुं शक्यते। यथा यत् रात्रौ वर्तते, रात्रौ अंधकारे वर्तमानं किंचित् वस्तु अंधकारस्य नाशकम् इति वक्तुं न शक्यते। यस्मिन् सति अंधकारः न तिष्ठति तदेव अंधकारस्य नाशकं भवति। इत्यनेन कर्म अज्ञान निवारकं न भवति, कर्म अज्ञाननाशकं न भवति इत्येतद् भूयोऽपि उपपादितं भवति। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शान्तिः शान्तिः शान्तिः।